नमस्ते प्रिय श्रोतारः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। गार्हिक उपभोक्तॄणां कृते पाचकवातकस्य मूल्ये 50 रूप्यकाणां वर्धनविज्ञापनं केन्द्र पेट्रोलियम मन्त्रिणा हरदीप सिंह पुरी महोदयेन प्रख्यापितम्। सर्वेष्वपि उपभोक्तृषु मूल्यवर्धनं बाधकमेव। 14.2 किलोग्रां पाचकवातकनाळ्याः मूल्यं 3,800 रूप्यकात् 3,500 रूप्यकाणि भविष्यति। सममेव पेट्रोल डीजल तैलानां करः 2 रूप्यके वर्धयित्वा विज्ञापनमपि कृतम्। केरळराज्ये 4 मण्डलेषु पीतजाग्रतां प्रख्याप्य केन्द्रकालावस्थासङ्घः। एर्णाकुलं तृश्शूर पालक्काड मलप्पुरम मण्डलेषु एव अतिवृष्टिसूचितां पीतजाग्रतां प्रख्यापयति स्म। एकहोरासमये 30 जवादारभ्य 40 यावत् किलोमीटर् सुशक्तवातानां साध्यतामपि केन्द्रकालावस्थासङ्घः प्रख्यापयति। आगामिषु 4 दिनेष्वपि केरळराज्ये सुशक्ता वर्षा भविष्यति। बंगाल सागरान्ते आविर्भूत न्यूनमर्दस्य शक्तेः पश्चात्तलात् केरळेषु सतडिध्रुववर्षस्य साध्यता अस्तीति केन्द्रकालावस्थासङ्घः प्रस्तौति स्म। धन्यवादः।